तस्माद् गच्छस्वत्यत्वैको मेदिनीं च ससागरां पातालं तरसा मन्द यावत् बाणानमे पतन् युद्धेच्छा चेन्मनसि ते तर्ह्येहि त्वरितोऽसुर वीरैर्महाबलैः सर्वैर्नयामि यमसाधनं युगे युगे महामूढ हतास्त्वत्सदृशाखिल असङ्ख्यातास्तथा त्वां वै हनिष्यामि रणाङ्गणे साफल्यं कुरु शास्त्राणां धारणे तु श्रमोऽन्यथा तद्युध्यस्व मया सार्धं समरे स्मरपीडितः मा गर्वं कुरु दुष्टात्मन् यन्मेऽस्ति ब्रह्मणो वरः स्त्रीवद्यत्वे त्वया मूढ पीडितासुरसत्तमाः कर्तव्यं वचनं धातुस्तेनाहं त्वामुपागता श्रीरूपमतुलं कृत्वा सत्यं हन्तुं कृतागसम् यथेच्छं गच्छ वा मूढ पातालं पण्णगावृतम् हित्वा भूसुरसद्माद्य जीवितेच्छा यदस्ति ते व्यासोवाच इत्युक्त स ततो देव्या मन्त्रिश्रेष्ठो बलान्वितः प्रत्युवाच निशम्यासो वचनं हेतुगर्भितं देवी स्त्रीसदृशं वाक्यं भ्रूषे त्वं मदगर्विता क्वासो क्व त्वं कथं युद्धम् असम्भाव्यमिदं किल एकाकिनी पुनर्बाला प्रारब्धयौवना मृदुः महिषोऽसौ महाकायो दुर्विभाव्यं हि सङ्गतम् सैन्यं बहुविधं तस्य हस्त्यश्वरथसङ्कुलं पदातिगणसंविद्धं नानायुधविराजितं कश्रमकरीराजस्य मालतीपुष्पमर्दने मारणे तव वामोरु महिषस्य तथारणे यदि त्वां परुषं वाक्यं ब्रवीमि स्वल्पमप्यहं शृङ्गारे तद्विरुद्धं हि रसभङ्गात् बिभेम्यहं राजास्माकं सुररिपूर्वते राजास्माकं सुररिपूर्वतते त्वयि भक्तिमान् राममेव मया वाच्यं दानयुक्तं तथा वचः नो चेद्धन्म्यः मद्यैव बाणेन त्वां मृषावदां मिथ्याभिमानचतुरां रूपयौवनगर्वितां स्वामी मे मोहित श्रुत्वा रूपं ते भुवनातिगं तत्प्रियार्थं प्रियं कामं वक्तव्यं त्वयि यन्मया राज्यं तव धनं सर्वं दासस्ते महिष किल कुरु भावं विशालाक्षी त्यक्त्वा रोषं मृतिप्रदम् पतामि पादयोस्तेऽहं भक्तिभावेन भामिनि पट्टराज्ञी महाराज्ञो भव शीघ्रं शुचिस्मिते
त्रैलोक्यविभवं सर्वं प्राप्स्यसि त्वमनाविलं सुखं संसारजं सर्वं महेशस्य परिग्रहात् देव्युवाच शृणु साचिव वक्ष्यामि वाक्यानां सारमुत्तमं शास्त्रदृष्टेन मार्गेण चातुर्यमनुचिन्त्य च महेशस्य प्रधानस्त्वं मया ज्ञातं धिया किल पशुबुद्धिस्वभावोऽसि वचनात्तव साम्प्रतं मन्त्रिणस्त्वादृशा यस्य स कथं बुद्धिमान् भवेत् उभयो सदृशो योगः कृतोऽयं विधिना किल यदुक्तं स्त्रीस्त्वभावासि तद्विचारय मूढकिं पुमान्नाहं तत्स्वभावाभवं स्त्रीवेषधारिणी याचितं मरणं पूर्वं श्रिया त्वत्प्रभुणा यथा तस्मान्मन्येति मूर्खोऽसौ न वीररसवित्तमः कामिन्या मरणं क्लीभर् अतीदं शूरदुःखदं प्रार्थितं प्रभुणा तेन महिषेनात्मबुद्धिना तस्मास्त्रीरूपमाधाय कार्यं कर्तुमुपागता कथं बिभेमि त्वद्वाक्यैर्धर्मशास्त्रविरोधकैः विपरीतं यदा दैवं तृणं वज्रसमं भवेत् विदिश्चेत् सुमुखकामं कुलेशं तूलवत्तदा किं सैन्यैरायुधैः किं वा प्रपञ्चैर्दुर्गसेवनैः मरणं साम्प्रतं यस्य तस्य सैन्यैस्तु किं फलम् यदायं देहसम्बन्धो जीवस्य कालयोगतः तदैव लिखितं सर्वं सुखं दुःखं तथा मृतिः यस्य येन प्रकारेण मरणं दैवनिर्मितं तस्य तेनैव जायेत नान्यथेति विनिश्चयः ब्रह्मादीनां यथा काले नाशोत्पत्ति विनिर्मिते तथैव भवतः कामं किमन्येषां विचार्यते ये मृत्युधर्मिणस्तेषां वरदानेन दर्पिताः मरिष्यामो न मन्यन्ते ते मूढा मन्दचेतसः तस्माद्गच्छ नृपं ब्रूहि वचनं मम सत्वरं यदा ज्ञापयते भूप तत्कर्तव्यं त्वया किल माघवा स्वर्गमाप्नोतु देवा सन्तु हविर्भुजः